वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अद्य यावत् अस्माभिः रघुवंशस्य प्रथमसर्गस्य 16 श्लोकपर्यन्तम् अध्ययनं कृतं। तत्र संक्षेपेण किं किं जायमानं वर्तते तत् एकवारं वदामि। सर्वप्रथमं कालिदासेन मङ्गलाचरणं कृत्वा स्व अहङ्कारं परिहृत्य कथं रघुवंशीयाः भवन्ति, रघुवंशीयाणां वर्णनं रघूणाम् अन्वयं वक्ष्ये इति पङ्क्तिं स्थापयित्वा पञ्चमात् श्लोकात् नवमश्लोकपर्यन्तं रघूनाम् अन्वयं वक्ष्ये, नाम रघुवंशविषये रघूनां राज्ञां वर्णनम् अहं करिष्ये इति प्रतिज्ञां कृतवान्। ततः दशमे श्लोके सः लिखति कि सदसद्व्यक्तिहेतवः तं ग्रन्थं श्रोतुमर्हन्ति। यत्किमपि कार्यं मया क्रियते तत् कार्यं परीक्षार्थं सदसद्विवेक हेतवः व्यक्तिहेतवः ये भवन्ति, सन्तः जनाः विद्वांसः ये भवन्ति ते अत्र आगच्छेयुः इति प्रयोगः स्यात्, क्षम्यताम्। अत्र आगत्य ते परीक्षां कुर्युः इति उक्तवान्। ततः साक्षात् कथा स्वरूपं यद् वर्तते, प्रथमः तत्र मनु इति राजा अभूत्। सः माननीयः आसीत् मनीषिणां, ये विद्वांसः आसन् तेषु माननीयः राजा मनीषिणां माननीयः मनुः अभूत्। सः कीदृशः आसीत्? सः यथा प्रणवः ओंकारः छन्दसां नाम वेदानाम् आद्यः वर्तते, तादृशः महीक्षिताम् आद्यः राजा अभूत्। प्रथमः एव राजा मनुराजा इति उच्यते। तस्य वंशे, मनोः वंशे शुद्धिमत्तरः दिलीपः प्रसूतः सञ्जातः। तस्य कृते अपि एका उपमा प्रदत्ता कालिदासेन। यथा क्षीरनिधौ इन्दुः सञ्जातः, चन्द्रमा उत्पद्यते अथवा उत्पन्नः अभूत्, तथैव अस्य वंशे अपि, रघुवंशे अपि अथवा मनोः वंशे अपि दिलीपरूपी राजेन्द्रः, दिलीपरूपी राजेन्दुः सञ्जातः इति वर्णनं कालिदासेन कृतं। सः दिलीपः कीदृशः आसीत् तस्य वर्णनम् अस्माभिः सम्यक्तया अधीतं। 16 श्लोकपर्यन्तम् अस्माभिः दृष्टं सः कीदृशः तस्य आकारः, आकारसदृशः प्रज्ञया सदृशः तस्य शास्त्राध्ययनं केवलं शास्त्राध्ययनम् एव न, किन्तु शास्त्राध्ययनानुसारं कर्म अपि सः करोति स्म। कियत् दूरं तस्य कर्म प्रचलति स्म, यावत् फलोदयः न दृश्यते, यावत् फलसिद्धिः न जायते, तावत् सः किं करोति स्म? कर्म करोति स्म। तथैव 16 श्लोके एवम् उक्तं, सः राजा न केवल भयङ्करः न केवल कान्तगुणैः युक्तः। नाम भीमः राजा भयङ्करः वर्तते। कीदृशः भयङ्करः? राजगुणाः तादृशाः भवेयुः। प्रताप इत्यादिकं दृष्ट्वा अन्ये शत्रवः बिभेयुः। कान्तगुणैः युक्तः अपि राजा भवेत्। कान्तगुणः नाम किं? कुलशीलता, दाक्षिण्यं, प्रजापालनम् इत्यादि सर्वगुणाः नाम कान्तगुणाः। एते नृपगुणाः भवन्ति। भीमकान्तगुणैः सः दिलीपः युक्तः आसीत्। भीमगुणैः युक्तः आसीत्, अतः सः अदृश्यः आसीत्। अदृश्यः नाम कोऽपि तस्य उपरि अभिभवं न करोति स्म। तथैव सः राजा दिलीपः कान्तगुणैः युक्तः आसीत्। कान्तगुणैः युक्तः आसीत् इति कृत्वा सः राजा आश्रयणीयः अपि आसीत्।
तस्य समीपे जनाः गच्छन्ति स्म इति तस्य अर्थः। सः अर्णव इव बभूव। अर्णवस्य उपमा राज्ञः कृता। राज्ञः कृते अर्णवस्य उपमा प्रदत्ता। अर्णवः भयङ्करः अपि वर्तते, यतोहि यादांसि तत्र भवन्ति, नाम तत्र जलचराः भवन्ति। जलचरेभ्यः अस्माकं तु भयं सर्वदा भवति एव इति कृत्वा वयं समुद्रं प्रति साक्षात् न गच्छामः। किन्तु समुद्रे केवल जलचराः न भवन्ति, तत्र रत्नानि अपि भवन्ति इति कृत्वा समुद्रः अदृश्यः अपि वर्तते, आश्रयणीयः अपि वर्तते। तद्वत् अयं राजा दिलीपः आसीत् इति अस्माभिः पठितम्। अधुना पुनः तस्य एव वर्णनं कंटिन्यू भवति, तत् प्रदर्शयामि। इदं दृश्यते खलु। श्लोकमेकवारं पठामः। रेखामात्रमपि क्षुन्नादा मनोर्वर्त्मनः परं न व्यतीयुः प्रजा तस्य नियन्तुर्नेमि वृत्तयः। अस्य अन्वयः द्रष्टव्यः भवति। अन्वयः कथं कुर्मः? तत्र सर्वथा क्रियापदम् अन्वेष्टव्यम्। क्रियापदं किमस्ति? न व्यतीयुः, उल्लङ्घनं न कुर्वन्ति, न कृतवत्यः इति बहु भूतकालः कर्तुं शक्यते। प्रजाः तस्य न व्यतीयुः। किं न व्यतीयुः? मनोः वर्त्मनः मार्गस्य परं न व्यतीयुः इति अर्थः। कीदृशः मार्गः? क्षुन्नात् इति मार्गः। क्षुन्नात् नाम अभ्यस्त। अभ्यस्त नाम that which is well practiced. क्षुन्नात् इति शब्दस्य अर्थद्वयं क्रियते। that which is well practiced, that path of what? Of which person? Manoho vartmanah. Mano was first king. So that whatever rules Manu had created, same rules were followed in Dilip's kingdom. So all his subject used to follow all these rules of Manu, all rules which were said by Manu. So Manoho Vartmanah. Which kind of Vartmanah? Kshunnat. Kshunnat नाम किम? क्षुन्नात् इत्यस्य अर्थ भवति अभ्यस्त अथवा well spread. Second meaning, well spread. So how that meaning is coming? So I am taking from Sanjivani Tika. So you will come to know that. So now let's see Anvay first. You will understand the meaning. Niyantuhu tasya prajaha. Niyantuhu, it can be taken as Sikshakah, Acharyah. So Acharyasya, so Dilipah was like teacher, because he used to follow all rules, and through him all praja used to follow that same path. So that's how he becomes either Acharya, or Niyantu can be taken as Sarathi, charioteer. So Niyantuhu tasya Dilipasya. So Niyantu shabda can be taken as charioteer, because Nemi Vrittayah word is being used. Nemi Vrittayah means what? That rim of wills. Both wills we can take. Vrittayah bahuvachanam yuktam prayuktam iti krutva prajaha
नेमिवृत्तयः can be taken as adjective of praja. Which kind of praja? Similar to nemivrittayah. Nemivrittayah means you know that rim of wheels. That what here their praja did. Prajaha navyatiyuhu means they never crossed that path. They followed that path. That is the meaning. Which path? वर्तते आमनोः. आ इति उपसर्गवद् दृश्यते. अस्य अर्थः किं कर्तव्यं? मया पूर्वमेव उक्तम्. एकः श्लोकः अस्माभिः अधीतः. सोऽहम् आजन्म शुद्धानां, तत्र आ इति प्रयुक्तम्. आफलोदय कर्मणाम्. आ इत्यस्य अर्थद्वयं भवति. आरभ्य इति प्रथमः अर्थः, पर्यन्तम् इति द्वितीयः अर्थः. अत्र आ इत्यस्य आरभ्य इति अर्थं स्वीकुर्मः. मनोः आरभ्य क्षुन्नाद् वर्त्मनः परम् इतस्ततः, परम् इत्यस्य इतस्ततः रेखा मात्रम् अपि न व्यतीयुः. ईषदपि ते मार्गं न जहार, न त्यक्तवन्तः. त्यक्तवत्यः प्रजाः इति स्त्रीलिङ्गं, न त्यक्तवत्यः इति अर्थः. So meaning is very simple, you understand now. His praja, whose praja? One who is like acting as driver, skillful driver. नियन्तुः तस्य नेमिवृत्तयः प्रजा. प्रजा कीदृशी? नेमिवृत्तयः, like a rim of wheel. A good charioteer, it is said that if driver is good, that chariot doesn't leave the path, it will follow path. If charioteer, those ashwas are good, right? We can see this prasanga in Kathopanishad also. If charioteer is mind or intellect is good, then that ratha will reach to goal, the dhyayam. It will never lose that path. In the similar way, his praja, Dilipa's praja, never left that path which was set by Manu. Rekha matram api, rekha matram means ishadapi, kinchidapi, margam vartmanah param na vyatiyuhu iti artha. Now let's see Sanjivani, it will be clearer. Niyantuhu, नियन्तु इत्यस्य अर्थद्वयं क्रियते. शिक्षकस्य, one who teaches, अथवा सारथेः च. Both way we can take, either शिक्षक a teacher or सारथि we can take. तस्य, तस्य कस्य? दिलीपस्य. सरलम् अर्थः. दिलीपस्य किं? प्रजाः. कीदृशी प्रजा? नेमिवृत्तयः प्रजा. Now for नेमिवृत्तयः, नेमिवृत्ति is singular shabda, बहुवचनं would be नेमिवृत्तयः. So now for that उच्यते संबंधिन्यः. दिलीपस्य संबंधिन, that which is related to Dileep. What? नेमिनां. नेमि means what? चक्रधाराणां वृत्तिः. वृत्तिः व्यापारः, तस्य बहुवचनं क्रियते. चक्रधाराणां वृत्तिः इव वृत्तिः व्यापारः यासां ताः नेमिवृत्तयः प्रजा इति अर्थः कर्तव्यः. Like चक्रधारा, their vyapara is to follow path. Wheel, or the wheel, rim of wheel should follow their path. In the similar way, praja should follow their path. They used to follow, that's what they are saying. So nemivrittayah praja. For nemi, they are giving some words from Yadava and from Amara Kosha. Chakradhara pradhinemihi iti Yadavah. Chakram rathangam tasya ante nemihi bhavati. रथस्य चक्रस्य अन्ते नेमिः भवति. तद्वेव उच्यते स्त्री स्यात् प्रधिः पुमान्.
इति उच्यते। प्रदिः इति पुमान् शब्दः पुल्लिङ्गशब्दः, नेमिः इति स्त्रीलिङ्गशब्दः। अस्तु, तद्विशेषणं प्रजायाः कृते। किन्तु सः मार्ग कीदृश आसीत्? आमनोः, आमनोः, मनुम् आरभ्य इति क्रियते। मनुः आरभ्य इति वक्तव्यं वस्तुतः। अत्र आ इत्यस्य कः अर्थः स्वीकृतः? उच्यते अभिविधिः नाम आरभ्य। अर्थद्वयं भवति आ इत्यस्य, अभिविधि तथा मर्यादा। मर्यादा इत्यस्य अर्थः पर्यन्तम्। उदाहरणम् अस्माभिः दृष्टम्, आफलोदयकर्मणां फलसिद्धिपर्यन्तम् इति मर्यादा अर्थ। आजन्मशुद्धानाम् इति अभिविधि अर्थः, आरभ्य। तदेव अर्थः अत्र स्वीक्रियते। आमनोः नाम मनोः आरभ्य, स्टार्टिंग फ्रॉम मनु। व्हाट उच्यते? क्षुन्नात् वर्त्मनः। क्षुन्नात् इत्यस्य कः अर्थः? उच्यते अभ्यस्तात्, दैट वाज वेल प्रैक्टिस्ड, दैट काइंड ऑफ वर्त्म। वर्त्म मीन्स पाथ, आचार पद्धति, अध्वनः। सेकेंड मीनिंग इज प्रहताच्च, प्रहतात्। नाउ one dhatu can have many meanings. R dhatu means to harati iti harah. That kind of prayoga if we do hatah, hanti iti hatah, kta pratyanta rupam bhavati hat. Kintu here prahata means that which is well spread. That meaning can be taken here, well spread. That path which was well spread or well practiced, both meaning we can take. That achara paddhati, param, adhikam. Adhikam means itastatah, here and there. Rekha matram api na vyatiyuhu. Next word is rekha matram api na vyatiyuhu. Means what? Rekha matram api tasya artha kriyate ishad api, kinchid api. Now how did this meaning came? So now संजीवनीकार टीकाकार मल्लिनाथः वदति, रेखा प्रमाणम अस्य इति रेखा मात्रम. व्हाट इज द प्रमाणम? रेखा प्रमाणम. रेखा प्रमाणम मीन्स व्हाट? किंचिदपि. इवन दिस even रेखा मात्रम अपि, one line also they didn't cross. That is the meaning. How this rekha matram shabda is formed? So uchyate pramane dvayasach dagnay matrachah. There is a sutra. So to show some pramana, they use some pratyayas. So matrach pratyaya is used to show pramana. So now ityadina matrach pratyaya. Sutra means pramane dvayasach dagnay matrachah. Ityanena sutrena matrach pratyaya has been added to what? Rekha shabda. Rekha matram api means what? Kinchidapi. Kinchidapi, ishad api. So that's how commentator use the meaning. Okay. पर शब्द विशेषणम एतत्. रेखा मात्रम अपि न व्यतीयुः. न व्यतीयुः तस्य अर्थः क्रियते न अतिक्रांतवत्यः. नाउ प्रजा शब्द इज स्त्रीलिंग. सो टू गिव सम प्रत्ययांत फॉर्म, तवतु प्रत्ययांत फॉर्म, दे आर सेइंग न अतिक्रांतवत्यः. इफ वी यूज लोकाः शब्दः, लोकाः मार्गम न व्यतीयुः, देन व्हाट वुड बी द तवतु प्रत्ययांत रूपम? न अतिक्रांतवन्तः. न अतिक्रांतवन्तः. लोकाः न अतिक्रांतवन्तः. दैट वुड बी द तवतु प्रत्ययांत फॉर्म. गतवान, गतवन्तौ, गतवन्तः. बिकॉज इट इज प्रजा शब्द इज स्त्रीलिंग, दैट्स हाउ गतवती, गतवत्यौ, गतवत्यः. इन द सिमिलर वे अतिक्रांतवती, अतिक्रांतवत्यौ, अतिक्रांतवत्यः, स्त्रीलिंग फॉर्म they have used. What is the whole meaning, or in summary,
What is the meaning of this shloka? Commentator says, Mallinath says, कुशल सारथि प्रेषिता रथ नेमयः इव तस्य प्रजाः पूर्वक्षुण्ण मार्गं न जहुः इति भावः. यथा कुशल सारथि भवति तेन प्रेषिता रथनेमयः यथा मार्गं न जहुः, यथा मार्गं न त्यजन्ति, तथैव दिलीपस्य प्रजाः, बहुवचनं, प्रजाः पूर्वक्षुण्ण मार्गं, that path which was well practiced and well spread, that margam na jahuhu iti जहार इत्यस्य लिट् लकारस्य बहुवचनं रूपं. जहार इत्यस्य त्यक्तवान् इति अर्थः भवति. जहुः त्यक्तवत्यः त्यक्तवन्तः इति अर्थः भवति. अस्य लिट् लकारः प्रयुक्तः. अस्तु, लिट् लकारस्य किं विशेषः? विशेषः परोक्षे लिट् उपयुज्यते. नाम किं? यत्किमपि कृत्यं तैः कृतं तत्तु अस्माभिः साक्षात् न धृतम् अथवा कालिदासेन न दृष्टम् इति कृत्वा तत् तेषां कालिदासस्य कृते अथवा अस्माकं कृते परोक्षं वर्तते. अस्माभिः साक्षात् न अधीतम् अथवा न दृष्टम् इति कृत्वा परोक्षे लिट् लकारः उपयुज्यते. अस्तु. Can you please say that in English, the lit lakara meaning you said just now? Lit lakarah naam, that when do we use lit lakara? It is said parokshe, when we haven't seen directly through our eyes. To show that, to say about that prasanga, we need to use lit lakarah. Ramah raja babhuva. We hear that Rama became king. We hear that, but we haven't seen. So we should not use Ramah Raja Abhavat अथवा Bhutavan अथवा Ramah Raja Abhavat. Abhavat we can use because this is Samanya. But mostly when we haven't seen that prasanga, that time we need to use lit lakara, because lit lakara is meant for that. So that's how they use. So in various kavyas, frequently you will find only lit lakara, because that is just katha we are hearing or we haven't seen directly. Hanji. So this Juhu you said, right? Jahu. So लटलकार मध्ये ते जुहती सारखं आहे का ते? न जहाति इति लट्लकार जहाति इति सिंग्युलर. जहाति शब्दस्य सर्वाण्यपि रूपाणि द्रष्टव्यानि. लट्लकारे जहाति त्यजति इति, त्यजन्ति इति बहुवचनं. जहाति जुहुतः एकवारं द्रष्टव्यमः मया रूपाणि अधुना न स्मर्यन्ते. अहं वदिष्यामि, दृष्ट्वा वदिष्यामि. So paroksha means like it's not in front of us, right? Aparoksha means in front of us. Aparoksha, paraksha. Pratyaksham means what we have been seeing, or we have seen directly through our eyes. That is called pratyaksha. Paroksha means we are just hearing, we haven't seen directly through our eyes. It is called paroksha. So there is no word like aparoksha which we use in Marathi. Paroksha and aparoksha. Aparoksha means that which is not what? That which is not pratyaksha, I guess. Aparoksha jnanam, paroksha jnanam. Need to think about these words. It will go to another topic now. I will enter into Vedanta, so I don't want to do that. Yeah, because we use it like, I think exactly opposite we use. In Marathi we said paroksha means samne, and maja aparoksha झालं म्हणून माझ्या मागे. I think we use it wrong. Okay.
we'll see that regarding, we will discuss in Siddhanta Kaumudis class, this word, 3 words we will see there. Now next shloka. प्रजानामेव भूत्यर्थं सताभ्यो बलिमग्रहीत सहस्रगुणम् उत्सृष्टुम् आदत्ते हि रसं रविः. अत्र किञ्चित् दोषः, टाइपोज वर्तन्ते. अत्र मकारः कर्तव्यः. आदत्ते इत्यत्र अपि मकारः भविष्यति. अस्तु. प्रजानाम् एव भूत्यर्थं सताभ्यो बलिमग्रहीत सहस्रगुणमुत्सृष्टुम् आदत्ते हि रसं रविः. Very simple shloka, you will understand by words only. सह दिलीपः. प्रजानां भूत्यर्थं, भूत्यर्थं वृद्ध्यर्थं, वृद्धिः भवेत् इति आकांक्षा. ताभ्यः, प्रजा शब्दः स्त्रीलिङ्गः वर्तते इति कृत्वा ताभ्यः प्रजाभ्यः, फ्रॉम दैट प्रजा बलिम् अग्रहीत. बलि इति शब्दस्य करः, टैक्सेस इति अर्थः भवति. बलिम् अग्रहीत. लाइक व्हाट? यथा रविः सहस्रगुणम् उत्सृष्टुम् रसम् आदत्ते. रविः रसम् आदत्ते, आदत्ते गृह्णाति. यथा रविः रसं गृह्णाति. किमर्थं रसं गृह्णाति? सहस्रगुणम् उत्सृष्टं, नाम आधिक्येन प्रदातुम्, उत्सृष्टुं दातुं प्रदातुं. आदत्ते गृह्णाति. सो लाइक सन sucks water to give thousands of rains in back. In the similar way, Raja Dilipah, the king Dileepa, collected taxes for what purpose? Prajanam eva bhutyartham, prajanam eva vruddhyartham, prajanam vruddhihi bhavet iti आकांक्षा इति इच्छा मनसि निधाय सह करम अगृहीत, सह बलिम अगृहीत. दैट इज द मीनिंग. वेरी सिंपल अन्वय आल्सो यू कैन डू. सह प्रजानां भूत्यर्थम एव ताभ्यः बलिम अगृहीत. अत्र पुनः टाइपो, अत्र मकारः भवेत्. हि व्हाई? यथा रविः सहस्रगुणम् उत्सृष्टुं दातुं रसम आदत्ते, रसम गृह्णाति. See, he received taxes from his subjects, in the sense praja, only for promotion of their welfare. For similar to like sun, the sun sucks up water simply to give it back 1,000-fold in the form of rain. So very simple shloka. Let's see Mallinatha what he says. सह राजा, राजा दिलीपः प्रजानां भूत्या अर्थाय, भूत्याः अर्थाय, भूति इज द वर्ड. षष्ठी विभक्ति क्रियते चेत् भूत्याः इति भवति. भूत्याः अर्थाय प्रजानाम् अर्थाय, तस्य समस्त वर्ड कृतः भूत्यर्थम. भूत्यर्थम मीन्स व्हाट? वृद्ध्यर्थम एव, फॉर वृद्धि. Only the purpose is to get promotion of their welfare. Okay. Arthena sah nitya samasa. There now this is the samasa vishayaka vishayah. So let's give up that because we haven't studied samasa 8. Grahana kriya vishesham cheta. Tabhyah prajabhyah. From praja. What he did? Balim. Balim nama kim? Shashthansha rupam. Karam agrahit. Now there used to be rule that whatever they used to get, they have to give 6th ansha of that in the form of taxes. So the praja used to give, so he collected that. What is the bali? What is the karam? Says bhagadheyah karah balihi iti amarakoshah. So you can either use बलि शब्द, कर शब्द अथवा भागधेयः शब्द for taxes. So see how many words for taxes.
तथा हि रविः सहस्रगुणाः कर्म यस्मिन् कर्मणि तद् यथा सहस्रगुणं. हाउ सहस्रगुणं शब्द इज मेड? सो सहस्रगुणाः यस्मिन् कर्मणि वर्तन्ते तादृशं कर्म सहस्रगुणम् इति अर्थः. सहस्रधा उत्सृष्टुम्. उत्सृष्टुम् इत्यस्य कः अर्थः उच्यते? दातुं. सहस्रगुणं दातुं, प्रदातुं. नाउ अनदर मीनिंग also we can do. उत्सृष्टुम् इत्यस्य उत्सर्जन क्रिया विशेषणं च एतत्. उत्सर्जन क्रिया नाम उत्सर्जन का अर्थ होता है कुछ प्रदान करना, कुछ उत्पन्न करके देना. ओके. नेक्स्ट वर्ड इज रसम. रसम नाम किम? रसम इत्यस्य अम्बु जलम इति अर्थः भवति. रसः इत्यस्य जलम इति अर्थः. रसम आदत्ते नाम किम? अम्बु आदत्ते. अम्बु आदत्ते. आदत्ते इत्यस्य कः अर्थः उच्यते? गृह्णाति, कलेक्ट्स. For अम्बु शब्द, for रसम शब्द, they are giving विश्वकोश. रसः गंधे रसे स्वादे तिक्तादौ विषरोगयोः शृंगारादिद्रव्ये वीर्ये सहस्रधातुं न सहस्रधातु अम्बुपारदे. So many words they have giving for rasam shabda. Rasam can be swadah, tikta adau, visharogayoh, etc. etc. Now let's move to next shloka. We can cover only 4 or 5 shlokas and we haven't completed even 4 shloka today. Now samprati buddhi shaurya sampannasya tasya अर्थसाधनेषु परान अपेक्षत्वम् आह. सेना परिच्छदस्तस्य द्वयमेवार्थसाधनं शास्त्रेष्वकुण्ठिता बुद्धिः मौर्वी धनुषि चातता. यू कैन से आइदर बुद्धिर मौर्वी इति अपि वक्तुं शक्यते अथवा बुद्धिः मौर्वी धनुषि चातता. बोथ वे वी कैन चैंट. So both are correct. Now what is the actual meaning of this shloka? So let's see Anvaya. Tasya sena parichhadah abhut. That is the one line. Tasya sena dilipasya sena परिच्छेदः परिच्छदः. परिच्छदः नाम किं? छत्र चामरादि तुल्यम अभूत. मीन्स शोभा मात्रमेव अभूत. वस्तुतः सेना आसीत्, सेनायाः कोऽपि उपयोगः न इति अर्थः. नाम युद्धम् इत्यादिकं न भवति स्म. कस्मात्? द्वयमेव अर्थसाधनं. टू सॉल्व एनी प्रॉब्लम he used to use only 2 things. What? Shastreshu akuntita buddhi. He used to use intellect. Which kind of intellect? That was akuntita in Shastra. So that intellect which has studied well all Shastras, that kind of intellect he used to use to solve all problems. Means what? वो अपनी बुद्धि का यूज करके सारे प्रॉब्लम सॉल्व करते थे, पहला वाला सॉल्यूशन. और दूसरा, वो केवल अपने धनुष्य के ऊपर मौर्वी मतलब जा रखते थे. ही जस्ट यूज टू स्ट्रेच दैट बो, दैट्स इट. अभी चलाने की जरूरत भी नहीं पड़ती थी क्योंकि उससे डर जाते थे. सो ही यूज टू solve his all problems or accomplish all the object through buddhi and through dhanushya or through ja. 2 things only. So he never used his sena for fighting or accomplishing objects. That's how his greatness is. So he never fought for anyone or anything. That is the meaning. तस्य राज्ञः सेना चतुरंग बलम. सेना इत्यस्य कः अर्थः? सेना इत्यस्य चमू इति अपि अर्थः भवति, बलम इति अपि अर्थः भवति. अत्र प्रदीयते चतुरंग बलम. चतुर अंगानि यस्यां सेनायां भवन्ति, यथा गजः, अश्वः, पत्तिः इत्यादिकं सर्वं भवति. परिच्छाद्यते अनेन इति परिच्छदः. परिच्छदः बभूव. परिच्छदः बभूव नाम उपकरणं बभूवः. उपकरणं कस्य कृते?
उच्यते छत्र चामरादि तुल्यम अभूत इति अर्थः. Like chhatra and chamara is to show that greatness of king, or it is for just showing purpose. Chhatra and chamar is just for showing purpose. How Raja is well equipped, what sadhana sampanna is. In the same way, Sena also was for to show sadhana sampannata, to show his sampannata. That is the use of Sena. Okay. Now let's move to next word. Artha sadhanam. Arthasya नाम प्रयोजनस्य तु साधनम द्वयमेव. Whatever prayojana, whatever task he wanted to accomplish, he used to use only two ways. What? Dvayameva. What? First is Shastreshu akuntita buddhi. Akuntita avyahata buddhi. Buddhi which was unfold. How to pronounce this word? I don't know. Unfoiled. That which is not. What is that word? This one. F-I-E-D? F-O-I-L-E-D. Oh, foiled. Unfoiled. Na? Unfoiled. Unfoiled. New word. It is not simple commentary. It is Kale's, commentary. Yamar Kale. So he used very lucid words and difficult words. Okay, whatever. Something new we are learning. Arthasya prayojanam tu dvayameva. Shastreshu akuntita buddhi, avyahata buddhi, avyapruta buddhi. Iti patah. Anyat aparah api patah svikartum shakyate. And second one is dhanushi atata. Dhanushi atata means aropita. Maurvi ja. जा इत्यस्य कः अर्थः? स्ट्रिंग होती है ना धनुष्य की, वो. हाउ दैट स्ट्रिंग यूज टू बी आतता. इवन ही डोंट यूज टू पुट दैट बो, एरो ऑन दैट बो. ही जस्ट यूज टू स्ट्रेच दैट स्ट्रिंग. दैट्स इट. उतना ही काफी होता है. और वो जब छोड़ते हैं ना, उसका वो कुछ आवाज होता है, और उस आवाज से ही सामने वाला डर जाता था. तो देखो कितना पराक्रमी था. बिना युद्ध की इतना पराक्रम था. मौर्वी जा शिंजिनी गुणः इति शब्दः मौर्वी इत्यस्य कृते उपयुज्यते. दैट फॉर दैट स्ट्रिंग दोज वर्ड्स कैन बी यूज्ड. नाम व्हाट इज द मीनिंग ऑफ दिस श्लोक? नीति पुरस्सरम एव तस्य शौर्यम अभूत. ही यूज्ड टू फॉलो एथिक्स, एंड थ्रू दैट हिज राज्यम used to he used to run his kingdom. That's it. He never tried to fight with anyone, because all were afraid of him, because he was what? Bhayankara Raja, and Kantagunaihi api yukta asit. Now next, now Rajyamulam mantrarakshanam tasya asit ityah. Now how? I had a question. जी. Sorry, I just had one question. वो जो पिछले श्लोक में व्यापृता था, उसका क्या मतलब है? What does व्यापृता mean? हाँ, व्यापृता that which is engaged. Okay. Thank you so much. Sorry, I didn't mean to say. Two meanings, both patha beda we can take. Shastreshu akuntita, that which not क्या बोलते हो, क्या बोलेंगे, अकुंठिता मतलब जिसको रोका नहीं जा सकता, अथवा जो कभी रुकती. Not limited. Not limited. Not limited. ऐसा भी मीनिंग ले सकते हो. और अकुंठिता का मतलब जो कभी कुंठित नहीं होती. इसका प्रॉपर वर्ड मुझे ये तो है यहाँ